कथं तर्हि वक्तुरात्मोपदेशः शास्त्रदृष्ट्या तु उपदेशो वामदेववत् इदम् अन्यत्रापि उदाहृतमिति कृत्वा इदं सूत्रं प्रसिद्धं शास्त्रदृष्ट्या तु उपदेशो वामदेववत्। एतावता विचारेण इन्द्रस्य उपासनम् अत्र न विवक्षितम् इति तु लब्धम्। एवञ्च इन्द्रः उपासनम् उपदिशति मामुपास्व इति च वदति, परन्तु इन्द्रस्य उपासनं न विवक्षितम्। एवं तर्हि अस्मत्शब्दप्रयोगः कथं सङ्गच्छते इति प्रश्नस्य उत्तरम् उच्यते शास्त्रदृष्ट्या तु उपदेशः। एवम् अस्तु, जीव इत्यपि न, जीवो वा ब्रह्म वा स्यात्, आत्मा उपदिश्यते। नाम जीवश्चेदपि प्रत्यगात्मा एव, ब्रह्म चेदपि प्रत्यगात्मा एव, शुद्धं परमात्मतत्त्वं चेदपि प्रत्यगात्मा इति वक्तुं शक्यते। अस्तु, परमात्मा एव उपदिश्यते इत्येव स्वीकुर्मः। तथापि इन्द्रस्य वचनं कथं सङ्गच्छते? अहमिति मामुपास्व इति वचनम् अहङ्कारवादः, सः कथं योजनीयः इत्युक्ते शास्त्रदृष्ट्या इति, शास्त्रदृष्ट्या उपदिशति। इन्द्रो नाम देवतात्मा स्वम् आत्मानं परमात्मत्वेन अहमेव परं ब्रह्म इत्य आर्षेण दर्शनेन यथाशास्त्रं पश्यन् उपदिशति स्म मामेव विजानीहि इति। शास्त्रदृष्ट्या स्वस्य परमात्माभेदं मत्वा, शास्त्रदृष्ट्या मत्वा यथाशास्त्रम् उपदिशति, तर्हि एवमेव उपदेशो भवति। मां विजानीहि इत्येव भवति। अहम् इदानीं परमात्मस्थानीयः, अन्यथा क्षेत्रज्ञञ्चापि मां विद्धि इति कथं योजनीयं? क्षेत्रज्ञञ्चापि मां विद्धि इति भगवतः उपदेशः। वसुदेवपुत्रं श्रीकृष्णं विजानीहि इति तु विवक्षा नास्ति। एवं खलु, जीवब्रह्म ऐक्यमेव विवक्षितं। तर्हि परमात्मपक्षतः अयम् उपदेशश्चेत् एवं भाषा वर्तते सर्वत्र। तस्मात् सर्वत्र इयमेव रीति, अयमेव न्यायः योजनीयः। यथा तद्धैतत् पश्यन् ऋषिर्वामदेवः प्रतिपेदे अहं मनुरभवं सूर्यश्च इति तद्वत् वामदेववत् इत्यस्य व्याख्यानं। वामदेवः आत्मतत्त्वं साक्षात्कृत्य तस्य सर्वात्मभावम् आलोच्य अवगत्य भाषते। अहं मनुरभवम्, अहं सूर्यः अभवम् इति वामदेवः वदति। अहं नाम परमात्मा सर्वात्मकः इति स्वस्य परमात्माभेदं पश्यन् अहं सूर्यः अभवम्, अहं मनुरभवम् इति उपदिशति। तद्वदेव इदं योजनीयं। तद् यो यो देवानां प्रत्यबुध्यत स एव तदभवत् इति श्रुतेः। देवानां मध्ये यो यः साक्षात्कारं प्रत्यबुध्यत, साक्षात्कारं प्राप्तवान्, सः ब्रह्मैव अभवत्, ब्रह्मसाक्षात्कारं प्राप्य ब्रह्मैव अभवत् इति अस्ति। तर्हि ब्रह्मभावं आलोच्य एवम् उपदेष्टुम् अर्हति। यत्पुनरुक्तं मामेव विजानीहि इत्युक्त्वा विग्रहधर्मैरिन्द्रः आत्मानं तुष्टावा त्वाष्ट्रवधादिभिरिति तत्परिहर्तव्यम्। इन्द्रः स्वस्यैव स्तुतिं कृतवान् किल, तर्हि स्तुत्या तस्यैव उपास्यत्वं गम्यते इति शङ्का पूर्वपक्षिणा पृष्टमासीत्। मामेव विजानीहि इत्युक्तं तावन्मात्रं न, विग्रहधर्मैः शरीरधर्मैः इन्द्रः आत्मानं तुष्टावा, तर्हि तत्र इन्द्र एव तत्र उपास्यः इति किल प्रतीयते इत्युक्ते तत्परिहर्तव्यम्। अत्रोच्यते न त्वाष्ट्रवधादीनां विज्ञेय इन्द्रस्तुत्यर्थत्वेन उपन्यासः। पश्यतु, इन्द्रः इन्द्रस्य स्तुत्यर्थम् इदम् उक्तवान् इति भ्रमो न कर्तव्यः। इन्द्रस्य कस्यचित् देवतात्मनः स्तुत्यर्थम् इमानि वाक्यानि नोक्तवान्। कुतः? यस्मादेवं कर्म अहं तस्मात् मां विजानीहि इति। यस्मादहम् एवं कर्म
एवं कर्म इत्युक्ते अतिघोरं कर्म कृतवान्, त्वाष्ट्रं हतवान्, अरुन्मुखान् यतीन् शालावर्गेभ्यः दत्तवान्। एतत् सर्वम् इन्द्रस्य महिमा इति न। कुतः इन्द्रस्य महिमा चेत् तावदेव वक्तव्यं। त्वाष्ट्रम् अहनम् अरुन्मुखान् यतीन् शालावर्गेभ्यः प्रायच्छं तावदेव वक्तव्यं। परन्तु तावन्मात्रं न वदति। किं वदति? तदुक्त्वा तेन यत् पापं जायते ततः मम सम्बन्धो नास्ति इति वदति। तेन यत् पापं सम्भाव्यते तन्मयि न जायते। किमस्ति वाक्यं? लोमापि न मीयते इत्येकं वाक्यम् आगच्छति। तत् कुत्र अस्ति? लोमापि न मीयते इत्यस्ति। तदन्यत् लोको मीयते इत्यस्ति। अत्रैव आगच्छति, पश्यतु, अत्रैव आगच्छति। भाष्यकाराः उद्धृत्य लिखन्ति, तस्य मे तत्र लोम च न मीयते स यो मां वेद न ह वै तस्य केनचन कर्मणा लोको मीयते इति पूर्णं वाक्यम्। इदं पूर्वपक्षनिरूपणकाले आच्छाद्य उक्तं। तस्य मे तत्र लोम च न मीयते। मम लोम्नः अपि चलनं न भवति एवं कृत्वा, मम स्पर्श एव न भवति इति। तज्जन्यस्य फलस्य मम सम्बन्धः एव नास्ति इति। न केवलं मम सम्बन्धो नास्ति, यः एवं तत्त्वज्ञानं प्राप्नोति तस्यापि सम्बन्धो न भवति। एवञ्च मम वैयक्तिकः कोऽपि महिमा अयं न, किन्तु मम एवं विधं विज्ञानं प्राप्तं ब्रह्मसाक्षात्कारात्मकं, तस्य अयं महिमा इति लभ्यते। तस्मात् इन्द्रत्वेन इन्द्रस्य स्तुत्यर्थं न, किन्तु ब्रह्मविज्ञानवत्वेन इन्द्रस्य स्तुत्यर्थं। तर्हि ब्रह्मविज्ञानस्य स्तुत्यर्थमिति पर्यवस्यति। तदुच्यते। कथं तर्हि स्तुत्यर्थत्वेन? पश्यन्तु, विज्ञानस्तुत्यर्थत्वेन इन्द्रः स्वात्मानं स्तौति। कुतः? सः विज्ञानवान्, तस्मात् मम एवं महिमा प्राप्तः। यदि इन्द्रस्यैव केवलम् अयं महिमा स्यात् तर्हि वाक्यशेषो नोपपद्यते। यः एवं वेद तस्यापि एवं भवति इति उच्यते। यत् कारणं त्वाष्ट्रवधादीनि साहसान्युपन्यस्य परेण विज्ञानस्तुतिम् अनुसन्दधाति तस्य मे तादृशस्य मम तत्र लोम च न मीयते, न हिंस्यते इत्यर्थः। मीयते स यो मां वेद न ह वै तस्य केनचन कर्मणा लोको मीयते। अत्र लोकशब्दस्य ब्रह्म इत्यपि अर्थः उक्तः इति दृश्यते। अस्तु, तस्य पापं कर्म न भवति इति तात्पर्यं। रत्नप्रभायां पूर्वमेव इदं वाक्यं व्याख्यातं। पश्यतु पुनः। मीयते इत्यस्य हिंस्यते इत्यर्थः उक्तः। एवञ्च तात्पर्यं किमस्ति? लोकशब्दस्य मोक्षः इति वा? अस्तु, मम कश्चिदपि प्रतिबन्धो न भवति इत्यर्थः। ब्रह्मज्ञानं नास्ति चेत् महत्पापं सम्भाव्यते, नो चेत् पापं नास्ति। एवञ्च ज्ञानस्यैव इयं स्तुतिः इति प्राप्ताप्राप्तविवेकेन पर्यवस्यति। एतदुक्तं भवति। यस्मात् ईदृशान्यपि क्रूराणि कर्माणि कृतवतो मम ब्रह्मभूतस्य लोमापि न हिंस्यते स यः अन्योपि मां वेद न तस्य केनचिदपि कर्मणा लोको हिंस्यते इति। अन्योपि मां वेद इत्यस्य अर्थः कः इदानीम्? अन्योपि एवं रीत्या ब्रह्म उपास्ते, ब्रह्मोपासनं कृत्वा ब्रह्मसाक्षात्कारं प्राप्नोति, तस्यापि एवमेव कर्मसंस्पर्शो न भवति इति इदानीं निर्णयः कृतः खलु। शास्त्रदृष्ट्या उपदेशः, शास्त्रदृष्ट्या उपदेशश्चेत् निर्णयो जातः। ब्रह्माभेदं स्वीकृत्य ब्रह्मैव साक्षात् आगत्य उपदिशति चेत् या भाषा स्यात्, कल्पनया उच्यते, तया भाषया इन्द्रः इदानीं भाषते।
परमात्मैव साक्षात् आगत्य यदि उपदिशेत् तर्हि कां भाषाम् आश्रित्य उपदिशेत्? तां भाषाम् आश्रित्य इदानीं ब्रह्मसाक्षात्कारवान् उपदिशति इति मन्तव्यं। विज्ञेयन्तु ब्रह्मैव प्राणोऽस्मि प्रज्ञात्मा इति वक्ष्यमाणं। ब्रह्मैव प्राणोऽस्मि प्रज्ञात्मा इति, अतः ब्रह्मैव विज्ञेयं, तस्मात् ब्रह्मवाक्यमेतत्। अग्रे जीवमुख्यप्राणलिङ्गान्नेति चेन्न उपासात् त्रैविध्याद् आश्रितत्वादिह तद्योगात्। दीर्घं सूत्रम्। एवञ्च ब्रह्मनिर्णयो जातः इति मन्यताम्। परन्तु भवतु कथञ्चित् ब्रह्मणः निर्णयः ब्रह्मैव अत्र उपास्यम् इति निर्णये कृतेपि अत्र जीवलिङ्गानि सन्ति इति तु निराकर्तुं न शक्यते। जीवलिङ्गानि सन्ति, मुख्यप्राणस्यापि लिङ्गानि सन्ति। तेषां लिङ्गानां का गति इति विचारणीयं। तदर्थम् अग्रिमं सूत्रं जीवमुख्यप्राणलिङ्गात् न इति। जीवलिङ्गं वर्तते किल, मुख्यप्राणलिङ्गं वर्तते किल, तर्हि तत्सर्वम् उल्लङ्घ्य ब्रह्मैव अत्र उपास्यम् इति कथं निर्णयः कर्तुं शक्यते? अस्तु, तर्हि कः निर्णयः तव इति पूर्वपक्षी प्रष्टव्यः। पूर्वपक्षी इत्थं मन्यते, ब्रह्मणः लिङ्गम् अत्र नास्ति इति न वदामि, परन्तु अन्येषामपि लिङ्गानि सन्ति इति कृत्वा सर्वेषाम् उपासनं विवक्षितम् इत्यस्तु। अनेकानि उपासनानि विधीयन्ते इत्यस्तु। ब्रह्मोपासनमपि विधीयते, जीवोपासनमपि विधीयते, मुख्यप्राणोपासनमपि विधीयते इति स्वीकार्ये का क्षतिः? मुख्यप्राणस्य लिङ्गं वर्तते, प्राणोऽस्मि इति वदति। अस्ति निराकृतः नाम किं भवति? निराकरणमपि न तिष्ठति इत्युक्ते प्राणशब्दः तत्र वर्तते, परन्तु प्रज्ञात्मा इत्यस्ति, चेतनधर्मः अचेतने न घटते। प्राणशब्दः परमात्मनि अन्यत्र न घटते इत्यपि अस्ति। प्राणशब्दस्तु मुख्यप्राणे रूढः, नाम काचन अनुपपत्तिः सर्वत्र अस्ति। न ब्रह्मणि प्राणशब्दः रूढः इति केन उक्तं? न भवता न पठितं। प्राणशब्दस्य ब्रह्मणि रूढिरस्ति इति अस्माभिर्नोक्तं। प्राणशब्दस्य मुख्यप्राणे एव रूढिः, प्राणपदेन लक्षणया ब्रह्म प्रतिपाद्यते इति उक्तं। तर्हि कश्चित् क्लेशः सर्वत्र अस्ति। प्राणलिङ्गम् अस्ति भोः, तावदेव। इदं शरीरं परिगृह्य उत्थापयति इति प्राणस्यैव लिङ्गं न इति वक्तुं न शक्यते। प्राणस्यैव सूचकं तत्। यद्यपि अध्यात्मसम्बन्धभूमदर्शनात् न पराचीनस्य देवतात्मनः उपदेशः, तथापि अस्तु इन्द्रं त्यजामः, यद्यपि अध्यात्मसम्बन्धभूमदर्शनात् अध्यात्मसम्बन्धः बाहुल्येन दृश्यते, तस्मात् परोक्षस्य पराचीनस्य कस्यचित् देवताविशेषस्य इदमुपासनम् इति मास्तु नाम। तथापि न ब्रह्मवाक्यं भवितुमर्हति, ब्रह्मैव अत्र उपास्यम् इति झटिति निर्णेतुं न शक्यते। कुतः? जीवलिङ्गात् मुख्यप्राणलिङ्गाच्च। जीवस्य तावत् अस्मिन् वाक्ये विस्पष्टं लिङ्गम् उपलभ्यते। न वाचं विजिज्ञासीत वक्तारं विद्यात् इति। वाचं विजिज्ञासीत न वाचं विजिज्ञासीत, वक्तारं विजिज्ञासीत, वक्तारं विद्यादित्यस्ति। ब्रह्म तु वक्ता न भवति, वक्तृ न भवति। अमनः इति श्रुतेः। न वाचं विजिज्ञासीत वक्तारं विद्यादित्यादि। अत्र हि वागादिभिः करणैर्व्यापृतस्य कार्यकरणाध्यक्षस्य जीवस्य विज्ञेयत्वम् अभिधीयते। वागादि इन्द्रिय स्वामी जीवः वर्तते, अत एव स एव विज्ञेयः इत्यस्तु। तथा मुख्यप्राणलिङ्गमपि अथ खलु प्राण एव प्रज्ञात्मा इदं शरीरं परिगृह्योत्थापयति इति। इदं प्राणस्य लिङ्गं, शरीरस्य उत्थापनादिकं प्राणकार्यम् इति कृत्वा प्राणबलं नास्ति चेत् उत्थातुं न शक्यते।
अतः प्राणलिङ्गम् इति। शरीरधारणञ्च मुख्यप्राणस्य धर्मः। प्राणसंवादे वागादीन् प्राणान् प्रकृत्य तान् वरिष्ठः प्राण उवाच मा मोहमापद्यथाः अहमेव एतत् पञ्चधा आत्मानं प्रविभज्य एतत् बाणम् अवष्टभ्य विधारयामि। प्रश्नोपनिषदि युष्माभिः पठितमस्ति। इति श्रवणात् मुख्यप्राणः उवाच वागादीन् अन्यानि इन्द्रियाणि प्रति मुख्यप्राणः उवाच किमुवाच तान् वरिष्ठः प्राण उवाच। वरिष्ठः प्राणः नाम पञ्चवृत्तिः प्राणः। सः उवाच किमुक्तवान् मा मोहमापद्यथाः युष्माकं भ्रमो मास्तु अहमेव एतत् पञ्चधा आत्मानं प्रविभज्य एतद् बाणशब्देन शरीरमुच्यते। युष्माभिः इदं शरीरं धार्यते इति भ्रमो न कर्तव्यः। मया एव इदं शरीरं धार्यते इति प्राणेन इन्द्रियाणि प्रति उक्तम् इति श्रवणात् ये तु इमं शरीरं परिगृह्य इति पठन्ति तेषाम् इमं जीवम् इन्द्रियग्रामं वा परिगृह्य शरीरमुत्थापयति इति व्याख्येयम्। इदं प्रसङ्गात् उक्तं। किमस्ति तत्र श्रुतौ पाठभेदः। अहमेव एतत् पञ्चधा आत्मानं प्रविभज्य एतत् बाणम् अवष्टभ्य विधारयामि इत्यस्ति किल। तत्र न अत्र प्रश्नोपनिषदि अत्र अथ खलु प्राण एव प्रज्ञात्मा कौशीतक्योपनिषदि अत्रैव इदं शरीरं परिगृह्य इत्यस्ति। तत्र केचन इदम् इति स्थाने इमम् इति पठन्ति। इमम् इति श्रुतौ पाठभेदः। तर्हि इमम् इत्युक्ते इमं शरीरम् इति तु अन्वयो न कर्तुं शक्यते। शरीरम् इति नपुंसकलिङ्गशब्दः। तस्मात् इमम् इत्यस्य अर्थः प्रकारान्तरेण वक्तव्यः। किं कर्तव्यम् इत्युक्ते इमं जीवम् इति वा इमम् इन्द्रियग्रामम् इन्द्रियसमूहं परिगृह्य शरीरम् उत्थापयामि इति योजनीयम्। इदं प्रसङ्गात् उक्तम्। प्रज्ञात्मत्वमपि जीवे तावत् चेतनत्वादुपपन्नं। जीवे चेतनत्वात् जीवस्य चेतनत्वात् प्रज्ञात्मत्वम् इति पदं प्रज्ञात्मा इति पदं सम्यक् सङ्गच्छते। मुख्ये प्राणे तर्हि कथं योजनीयम् इत्युक्ते प्रज्ञासाधन प्राणान्तराश्रयत्वादुपपन्नमेव। मुख्यप्राणे प्रज्ञात्मत्वं सर्वथा न सङ्गच्छते इति न। मुख्यप्राणस्यापि प्रज्ञात्मत्वम् अध्यासवशात् सम्पद्यते। प्राणे अहमित्यभिमानः अस्ति किल। प्रज्ञात्मा अहं चेतनः अहम् इति शरीरं यदा गृह्यते तदा शरीरस्य चेतनत्वं प्रतीयते। अहमिति यदा प्राणो गृह्यते अध्यासवशात् तदा प्राणस्य चेतनत्वं प्रतीयते। तस्मात् तदादाय अध्यासमादाय प्रज्ञात्मत्वव्यवहारः लोकसिद्धम् अध्यासमादाय प्रज्ञात्मत्वव्यवहारः श्रुत्या कृतः इति योजयितुं शक्यते। प्राणे अहमित्यभिमानो नास्ति वा। अस्ति यदा प्राणो निर्गच्छति तदा अहं मरिष्यामि इति अस्ति किल। मम मरणं कदा इति मया व्यवह्रियते प्राणानां निर्गमनकाले। अहमेव प्राणः इत्येव। शरीरं न निर्गच्छति शरीरम् अत्रैव पतति। अहं लोकान्तरं गमिष्यामि इति वदति मुमूर्षुः। मम बहुकालं नास्ति इतः परम् अहं लोकान्तरं गमिष्यामि इति। अहं कः प्राणः इन्द्रियाणि वा। तर्हि अभिमानः वर्तते। एवं स्थूलशरीरं गच्छति इति नास्ति। तर्हि एतत् सर्वम् अभिमानमादाय आत्मा न गच्छति विभुत्वात्। व्यवहारः अध्यासवशादेव जीवमुख्यप्राणपरिग्रहे च किं जातम् एवञ्च प्रज्ञात्मत्वमपि मुख्येपि प्राणे प्रज्ञासाधन प्राणान्तराश्रयणात् उपपन्नमेव। गौणीवृत्तिर्वा भवतु इति। प्रज्ञासाधन प्राणान्तराश्रयत्वात् इत्युक्ते अत्र प्राणान्तरम् इत्यनेन इन्द्रियाणि गृह्यन्ते। इन्द्रियाणि प्रज्ञासाधनानि
किमस्ति प्रज्ञात्मत्वम् इति प्रज्ञात्मा इति पदं मुख्यप्राणे योजनीयं। गौणीवृत्तिः भाष्यकारैः प्रदर्शिता। का गौणी इत्युक्ते प्रज्ञासाधनप्राणान्तराश्रयत्वं गुणः। प्रज्ञासाधनप्राणान्तराश्रयत्वं गुणः कस्य गुणः? मुख्यप्राणस्य गुणः इति योजनीयं। प्रज्ञाज्ञानं तस्य साधनम् इन्द्रियाणि, तेषां तदेव इन्द्रियं प्राणान्तरशब्देन अत्र उक्तं। तेषाम् इन्द्रियाणाम् आश्रयो भवति खलु मुख्यप्राणः। आम्, मुख्यप्राणम् आश्रित्यैव इन्द्रियाणि प्रवर्तन्ते, तदधीनतया प्रवर्तन्ते इति। यदि मुख्यप्राणस्य शक्तिर्नष्टा तर्हि इन्द्रियाणि कार्यं न कुर्वन्ति, मुमूर्षोः तथा दृश्यते। तस्मात् किं जातं? प्रज्ञासाधनप्राणान्तराश्रयत्वात् प्राणान्तराश्रयत्वं मुख्यप्राणे वर्तते इति कृत्वा गौण्यावृत्त्या प्रज्ञात्मा अध्यासश्चेत् साक्षात्, अध्यासं पुरस्कृत्य चेत् साक्षात्, नो चेत् गौण्यावृत्त्या द्वेधा योजयितुं शक्यते। जीवमुख्यप्राणपरिग्रहे च प्राणप्रज्ञात्मनोः सहवृत्तित्वेन अभेदनिर्देशः स्वरूपेण च भेदनिर्देशः इति उभयथा निर्देशः उपपद्यते इति पूर्वपक्षी कथयति। अत्र द्वयोरेव ग्रहणम् उचितं भवति, मुख्यप्राणः जीवश्च, तयोरेव अत्र प्रतिपाद्यत्वम् इति यदि स्वीक्रियते तर्हि कानिचित् वाक्यानि सम्यक् सङ्गच्छन्ते इति। जीवमुख्यप्राणपरिग्रहे च प्राणप्रज्ञात्मनोः सहवृत्तित्वेन अभेदनिर्देशः स्वरूपेण च भेदनिर्देशः इति उभयथा निर्देशः उपपद्यते। उभयथा निर्देशः कुत्र अस्ति? यो वै प्राणः सा प्रज्ञा, या वै प्रज्ञा स प्राणः इति अभेदनिर्देशः। यो वै प्राणः सा प्रज्ञा, या वै प्रज्ञा सः प्राणः इति प्राणप्रज्ञयोः प्राणप्रज्ञात्मनोः अभेदनिर्देशः अस्ति। अनन्तरं भेदनिर्देशोऽपि अस्ति। सः ह्येतौ अस्मिन् शरीरे वसतः सः उत्क्रामतः इति। प्रज्ञात्मा प्राणः, एतौ प्रज्ञात्मा इति जीवः, जीवः प्राणश्च सहैव अस्मिन् शरीरे वसतः सहैव उत्क्रामतः गच्छतश्च इत्येवं भेदेन निर्देशः। सः इति कथनेन भेदनिर्देशः भवति। सहत्वं भेदेन खलु उपपादनीयम्। एवञ्च भेदनिर्देशः अभेदनिर्देशश्च वर्तते। अत्र भेदनिर्देशः अभेदनिर्देशश्च कयोः? जीवस्य मुख्यप्राणजीवयोः। तथा च जीवमुख्यप्राणयोः परिग्रहे एतौ निर्देशौ घटेते इति वदति युगपत्। सः इति यदा सः गच्छति सः आगच्छति इति कथनेन भेदः लभ्यते खलु, तावदेव। भेदेन निर्देशः भेदनिर्देशः, भेदस्य निर्देशो न। जीवमुख्यप्राणपरिग्रहे च प्राणप्रज्ञात्मनोः सहवृत्तित्वेन अभेदनिर्देशः स्वरूपेण सहवृत्तित्वेन अभेदनिर्देशः स्वरूपेण च भेदनिर्देशः इति योजयितुं शक्यते। वस्तुगत्या अनयोः अभेदो नास्ति, वस्तुगत्या अभेदो नास्ति, भेद एव। तथापि यो वै प्राणः सा प्रज्ञा इति अभेदनिर्देशो वर्तते। अयम् अभेदनिर्देशः कुतः इत्युक्ते गौणः सः वृत्तित्वं पुरस्कृत्य सः कार्यं कुरुतः इमौ इति कृत्वा तदादाय अभेदनिर्देशः कथञ्चित् योजयितुं शक्यते। स्वरूपेण च भेदो वर्तते इति कृत्वा भेदनिर्देशश्च योजयितुं शक्यते। एतत् सर्वं कदा सम्भवति? अत्र जीवमुख्यप्राणयोरेव परिग्रहश्चेदेव सम्भवति, नो चेत् न सम्भवति इति। ब्रह्मपरिग्रहे तु किं कस्मात् भिद्येत? अत्र प्राणशब्देन ब्रह्मैव उच्यते इत्युक्ते इदं सर्वं योजयितुं न शक्यते। किमर्थं? ब्रह्मणः उत्क्रमणादिकं नास्ति, ब्रह्मणः उत्क्रमणं नास्ति। जीवस्य चेत् उत्क्रमणम् अस्ति। जीवस्य स्वतो विभुत्वेपि लिङ्गशरीर उपष्टब्धरूपेण जीवः उत्क्रामति इति व्यवहारस्तु वर्तते। ब्रह्म उत्क्रामति इति व्यवहारः क्वापि नास्ति।
जीवस्य आध्यासिकं वा उत्क्रमणमस्ति, ब्रह्मणस्तु नास्ति। अन्तर्यामिणः उत्क्रमणम् इति व्यवहारः अस्ति वा? नास्ति। तावदेव। तस्मात् ब्रह्मपरिग्रहे इदं सर्वं योजयितुं न शक्यते। तस्मादिह जीवमुख्यप्राणयोः अन्यतरः उभौ वा प्रतीयेयाताम्, उपास्यत्वेन प्रतीयेयाताम्, अन्यतरः अथवा विनिगमनाविरहे अन्यतरस्य ग्रहणे विनिगमकं वक्तव्यं। यदि किमपि बलादन्विष्यमाणे अपि विनिगमकं न लभ्यते, उभौ उपास्येयाताम्, प्रतीयेयाताम् इति उपास्यत्वेन प्रतीयेयाताम् न ब्रह्मणः अत्र उपास्यत्वं न प्रतीयते अस्माकम् इति पूर्वपक्षी। इति चेत् इदानीम् एतावता अन्तिमं सिद्धान्तः, अन्ते सिद्धान्तस्य उपसंहारः क्रियते। एतावता सूत्रस्य जीवमुख्यप्राणलिङ्गान् नेति चेन्न इति पर्यन्तं व्याख्यानं जातम्। इति चेन्न इतः परं खण्डनं क्रियते। उपासात् त्रैविध्यात्, नैतदेवम् उपासात् त्रैविध्यात्। उपासनम् इत्यर्थः। अत्र आपत्तिपरं पदं यद्येवं भवदुक्तरीत्या उच्येत तर्हि किम् एकं प्रष्टव्यं। जीवस्य उपासनं प्रतीयते, मुख्यप्राणस्य उपासनं प्रतीयते इति भवता उक्तं। किं ब्रह्मलिङ्गं नास्ति वा अत्र? अस्ति, तत् कुतः विस्मृतम् इति पूर्वपक्षी प्रष्टव्यः। यं त्वं मनुष्याय हिततमं मन्यसे इति हिततमत्वं ब्रह्मलिङ्गम् उपक्रमे वर्तते। उपसंहारे अपि आनन्दः, अजरः, अमृतः इत्यादि वर्तते। तर्हि ब्रह्मलिङ्गं नास्ति इति तु न, तदपि योज्यताम् इति वक्तव्यम्। एतत् सर्वं मध्ये योजनीयं। तर्हि इदानीम् अस्तु, तदप्यस्तु। पूर्वपक्षी किं कुर्यात् इदानीं? त्रीण्युपासनानि अत्र विधीयन्ते इति स्वीकर्तव्यं भवति। तर्हि उपासात् त्रैविध्यात् इति कथनस्य अर्थः कः? उपासात् त्रैविध्यापत्तेः, त्रिविधमुपासनम् अस्मिन् प्रकरणे विधीयते इत्यापद्येत। आपद्येत इति कोऽर्थः? अस्तु, त्रिविधमुपासनं विधीयताम्। तदा उच्यते एवं सति त्रिविधम् उपासनं प्रसज्येत, जीवोपासनं, मुख्यप्राणोपासनं, ब्रह्मोपासनं चेति। न च एतत् एकस्मिन् वाक्ये अभ्युपगन्तुं शक्यम् इति। इष्टापत्या परिहर्तुं न शक्यते। नोक्तं, परन्तु पूर्वोक्तं गृहीतव्यम्। एवञ्च किं स्यात्? भवदुक्तरीत्या योजने क्रियमाणे सम्यगिति भाति, परन्तु क्लेशो वर्तते। कुतः? त्रिविधमुपासनम् अस्मिन् प्रकरणे विधीयते इति प्रसज्येत इति। तदानीम् अस्माभिः इष्टापत्या परिहर्तुं शक्यते वा? भवतु त्रिविधमुपासनम् इति चेत् न शक्यते इति वदति भाष्यकारः। न च एतत् नाम त्रिविधमुपासनम् एकस्मिन् वाक्ये अभ्युपगन्तुं न युक्तम्। एकस्मिन् वाक्ये त्रिविधम् उपासनम् एकेन वाक्येन विधीयते इत्युच्यते चेत् वाक्यभेदो भवति इति। सम्यक् वा? न सम्यक्, इदमपि सम्यक् न इति पुनः शङ्का कर्तव्या। कुतः? एकं वाक्यं वा? बहूनि वाक्यानि सन्ति किल? बहूनि वाक्यानि सन्ति। अतः किं कर्तव्यं? बहूनि वाक्यानि सन्ति इति एकः विचारः मध्ये। भाष्यकारे किं लिखितम्? एकेन वाक्येन अनेकानि त्रीणि उपासनानि विधीयन्ते चेत् वाक्यभेदो भवति। तद् यथाश्रुतमपि योजयितुं शक्यते। एकस्मिन् वाक्ये इत्येव। कथं नाम? अत्र उपासनाविधायकं वाक्यं तु एकमेव। तं माम् आयुरमृतमित्युपास्व, प्राणोऽस्मि प्रज्ञात्मा, तं माम् आयुरमृतमित्युपास्व, इदमेव वाक्यम् उपासनाविधायकम् इति यदि स्वीक्रियते, इतः परं बहूनि लिङ्गानि, एवं किल?
इन्द्रस्य उपासना प्रतिपादकं वाक्यं किम् इत्युक्ते प्राणोऽस्मि प्रज्ञात्मा तं माम् आयुरमृतमित्युपास्व इदमेव उपासना प्रतिपादकं वाक्यम् उपासनायाः उत्पत्तिविधिः इति वक्तुं शक्यते इदमेव तर्हि बहूनि लिङ्गानि अस्मिन् प्रकरणे बहूनां लिङ्गानि सन्ति इति मत्वा तत्सर्वमादाय अस्मिन् एकस्मिन् वाक्ये त्रिविधम् उपासनं विधीयते इति यदि उच्यते तर्हि वाक्यभेदः खलु एवं योजनीयं तदा कश्चित् वदेत् पूर्वपक्षी तथा न अभिप्रायः पूर्वपक्षिणाम् एवम् अभिप्रायो न इदमेकमेव वाक्यम् उपासनाविधिपरम् इति मास्तु भिन्नभिन्नलिङ्गानि सन्ति किल तानि लिङ्गानि पुरस्कृत्य तैः भिन्नभिन्नवाक्यानि कल्पनीयानि प्राणस्य लिङ्गं मुख्यप्राणस्य लिङ्गम् अन्येन वाक्येन उपस्थाप्यते ब्रह्मणो लिङ्गम् अन्येन वाक्येन उपस्थाप्यते इन्द्रस्य लिङ्गम् अन्येन वाक्येन उपस्थाप्यते भवतु इन्द्रं त्यजामः जीवस्य लिङ्गम् अन्येन वाक्येन उपस्थाप्यते अस्ति जीवस्य ब्रह्मणः मुख्यप्राणस्य च लिङ्गम् एकेन वाक्येन उच्यते वा नास्ति किल तत् प्रतिपादकानि भिन्नानि वाक्यानि सन्ति तत्र भिन्नं वाक्यं प्रकल्प्य उपासनविधिं स्वीकुर्मः तत्र उपासीता इति श्रवणे एव उपासनाविधिः इति नास्ति किल उपनिषत्सु निर्बन्धः मया बहुवारम् उक्तम् उपासीता इति श्रवणं न अपेक्षते इति नास्ति एवञ्च माम् उपासीता इति तु अत्रैव अस्ति भवतु नाम अन्यत्र उपासीता इति नास्ति कल्पयामः उपासनं गौरवम् इति न प्रष्टव्यं भिन्नं वाक्यं वर्तते तर्हि किं वक्तव्यं तदुपरि उच्यते उपक्रमोपसंहाराभ्यां हि वाक्यैकत्वम् अवगम्यते इति वाक्यैकवाक्यता अवगम्यते इत्यर्थः इदानीं या कल्पना भवता उक्ता सापि न युक्ता कुतः अत्र उपक्रम उपसंहाराभ्याम् आरम्भे प्राणस्तथानुगमात् इत्यत्र उक्ता या युक्तिः आद्यसूत्रेण उक्ता या युक्तिः तया युक्त्या इत्युक्ते उपक्रमोपसंहाराभ्याम् इदम् एकं प्रकरणम् इत्यवगम्यते एकं प्रकरणम् इत्यवगम्यते तर्हि एकस्मिन् प्रकरणे एकस्यैव उपासनं विधातव्यम् एकं प्रकरणम् इत्युक्ते वाक्यैकवाक्यता वर्तते एकस्य कस्यचित् उपासनस्य विधानाय वाक्यैकवाक्यता अत्र वर्तते तस्मात् एकं प्रकरणम् एकं वाक्यमिति स्वीकृत्य एकस्मिन् वाक्येन न्याय्यम् इत्युक्तं वाक्यैकवाक्यतां स्वीकृत्य अस्ति तत् प्रसङ्गात् इति वक्तव्यम् ओङ्कारोपासनप्रकरणे ओङ्कारस्यैव उपासनं विधातव्यं यदि अन्यत् किञ्चित् विधीयते इत्युच्यते चेत् प्रकरणात् उत्कृष्य प्रसङ्गात् विधीयते इति वक्तव्यं तथा वक्तुं शक्यते तद् अगतिकागतिरित्येव तत्र सा अगतिकागतिः स्वीकृता किमर्थमित्युक्ते विस्पष्टं ब्रह्मलिङ्गं वर्तते अत्र सर्वेषां लिङ्गानि सन्ति निर्णायकं नास्ति किमपि तस्मादेव क्लेशः एवञ्च ओङ्कारोपासनप्रकरणे ओङ्कारस्यैव उपासनं विधातव्यं नो चेत् तद् ओङ्कारोपासनप्रकरणम् इति नोच्यते प्रसङ्गात् अन्यस्य उपासनं पतितं चेत् तत् बलवता निर्णायकेन लिङ्गेन निर्णेतव्यं तर्हि प्रसङ्गात् इति स्वीकुर्मः तदानीं प्रकरणेन सम्बन्धो नास्ति प्रकरणेन सम्बन्धो तत्र प्रकरणेन कथञ्चित् सम्बन्धो वर्तते तदपि ओङ्कारसम्बद्धमेव अवगतं खलु वस्तुगत्या एवं वक्तव्यं मया इदानीम् उक्तमपि समाधानं नावश्यकम् एवं वक्तव्यं भोः तत्र किमस्ति प्रकरणात् प्रसङ्गादिति न वक्तव्यं तत्र प्रकरणभङ्गो न जातः ज्ञायते वा प्रकरणभङ्गः जातो वा तत्र न जातः किमर्थम् आकाशपदस्य ब्रह्मपरत्वं निर्णीतं ब्रह्मत्वेन रूपेण किम् उपास्यते ओङ्कार एव उद्गीतावयवः ओङ्कारः
तस्मात् ओङ्कारोपासनमेव तदपि ब्रह्मत्वेन इति विशेषः ज्ञायते खलु। तस्मात् ओङ्कारोपासनप्रकरणस्य विच्छेदो न जातः, किमपि नास्ति। प्रकृते तथा नास्ति, प्रकृते सर्वाणि लिङ्गानि वितीर्णानि तावदेव। तत्र तु ओङ्कारोपासनप्रकरणस्य भङ्गम् अकृत्वैव तद् ब्रह्मोपासनं न ज्ञातव्यम्। आकाशाधिकरणे आकाशपदेन ब्रह्म उच्यते इति निर्णये कृतेपि तद् ब्रह्मोपासनमिति न, ब्रह्मत्वेन ओङ्कारस्य उपासनं प्रतीकोपासनम्। अवगतं वा? न, उपासनाविशेष्यः ओङ्कारः, प्रकार एव ब्रह्म। तद् ओङ्कारोपासनमिति वक्तव्यं वा ब्रह्मोपासनमिति वक्तव्यं वा इति कथं निर्णयः इत्युक्ते विशेष्यं किमिति निर्धार्य। ब्रह्मत्वेन ओङ्कारः उपास्यः इत्युक्ते ओङ्कारः खलु विशेष्यः, उद्गीतावयवः ओङ्कारः। तस्मात् प्रकरणभङ्गो न जातः। कुत्र जातः इत्युक्ते अन्तरादित्ये हिरण्मयपुरुषो दृश्यते इत्यत्र तत्तु प्रसङ्गात्। अथ यदन्तरादित्ये हिरण्मयपुरुषो दृश्यते तत्र अथशब्देन मध्ये ईषत् प्रकरणविच्छेदं कृत्वैव तदुच्यते। श्रुतिरेव स्वयम् अथ इति अथशब्देन प्रकरणविच्छेदं तत्कालं कृत्वा प्रसङ्गात् ब्रह्मोपासनं विधत्ते। तच्च ब्रह्मोपासनं, तत् प्रतीकोपासनं न। तदिदानीम् ओङ्कारोपासनप्रकरणे मध्ये पतितं। तत्र पूर्वोक्तं मया पूर्वोक्तन्यायः योजनीयः। एते सर्वे सूक्ष्माः विषयाः, एवं लिखित्वा ग्रन्थे न लभ्यते। कस्य प्रकरणं सम्यक् सूक्ष्मेक्षिकया परीक्षणीयं, तदा ज्ञायते। एवञ्च आकाशाधिकरणे वा प्राणाधिकरणे वा ब्रह्मदृष्टिः कर्तव्या इति उच्यते इति कृत्वा ब्रह्मोपासनं विधीयते इति ओङ्कारोपासनप्रकरणस्य विच्छेदो जातः इति न। अन्तरादित्ये हिरण्मयपुरुषो दृश्यते इत्यत्र तु तत् कर्माङ्गावबद्धम् ओङ्कारोपासनं न इति कृत्वा तत्तु प्रसङ्गात् इति वक्तव्यम्। तत् सम्यगेव, तत्र ब्रह्मलिङ्गमादाय निर्णयः कर्तुं शक्यते इति कृत्वा तत्र तथा निर्णयः अस्तु। यानि जीवलिङ्गानि उपन्यस्तानि भवता तानि जीवस्य असाधारणानि लिङ्गानि न भवन्ति। शरीरवत्वश्रवणं रूपवत्वश्रवणम् इत्यादिकं ब्रह्मण्यपि योजयितुं शक्यन्ते इत्युक्त्वा खलु सिद्धान्तिना समर्थनं कृतं। तस्मात् तत्र क्लेशो नास्ति, ब्रह्मैव उपास्यम् इति वक्तुं क्लेशो नास्ति। अत्र तु क्लेशो वर्तते। अत्र तु क्लेशो वर्तते इत्युक्ते अत्र त्रिविधम् उपासनं विधीयते प्रसङ्गात् इति वक्तव्यं स्यात्। यदि भवदुक्तरीत्या ब्रह्मण इदं प्रकरणं भवतु उपक्रमोपसंहाराभ्याम् अस्य प्रकरणस्य ब्रह्मपरत्वं निर्णीयते, भवतु इदं ब्रह्मप्रकरणं, मध्ये मध्ये अन्येषामपि उपासनानि विधीयन्ते इति स्वीकर्तव्यं चेत् अस्य समग्रस्य किं भवति, ब्रह्मप्रकरणत्वे निर्णीते सत्यपि अवान्तरं किञ्चित् उपासनं विधातुं न शक्यते इति न। परन्तु कदा वक्तव्यं, तस्यैव लिङ्गं तत् इति समर्थनं कर्तव्यं भवता। यत् प्राणलिङ्गम् इत्युक्तं, यत् मुख्यप्राणलिङ्गम् इत्युक्तं तन्मुख्यप्राणस्यैव लिङ्गं, मुख्यप्राणस्यैव लिङ्गं नाम मुख्यप्राणे अनन्यथा सिद्धं लिङ्गं तत्। एवञ्च यत् जीवस्य लिङ्गम् उक्तं तत् जीवे एव गमयितुं शक्यते, जीवस्य अनन्यथा सिद्धं लिङ्गं तत् इति भवता यदि व्युत्पाद्यते तर्हि अवश्यम् अङ्गीकरिष्यामः। तर्हि कथं योजनीयं ज्ञायते वा? इदं ब्रह्मणः एव प्रकरणम् उपक्रमोपसंहाराभ्यां निर्णीतं, ब्रह्मोपासनमेव अत्र प्राधान्येन विधीयते, तदङ्गत्वेन अन्यस्य कस्यचित् उपासनं विधीयते इति वा योजनीयम्, अथवा प्रसङ्गात् विधीयते इति वा योजनीयम्। द्वयी गतिः ज्ञायते खलु। ब्रह्मोपासनमेव इदं विधीयते अस्मिन् प्रकरणे, ब्रह्मण एव इदं प्रकरणं, ब्रह्मोपासनमेव अत्र प्राधान्येन विधीयते। तत्रैकवाक्यैकवाक्यता अस्ति। एतत् सर्वं निश्चित्यापि यदि अनन्यथा सिद्धं यदि प्राणलिङ्गं दृश्यते, अनन्यथा सिद्धं जीवलिङ्गं दृश्यते, तर्हि द्वयी गतिः। किं कर्तव्यं? यदि ब्रह्मोपासना अङ्गत्वेन प्राणोपासनं वा जीवोपासनं वा विधीयते इति वक्तव्यम्, अथवा प्रसङ्गात् स्वतन्त्रमेव प्राणोपासनं वा जीवोपासनं वा विधीयते इति वक्तव्यं। द्वयी गतिः।
तत्रापि गतिद्वये का गतिः कुत्र आश्रयणीया इत्यत्र किं नियामकम् इत्युक्ते यदि पृथक् फलं श्रूयते तर्हि स्वतन्त्रम् इति मन्तव्यं, यदि पृथक् फलं न श्रूयते तर्हि अङ्गम् इति मन्तव्यम्। अवगतम्? इयमेव व्यवस्था सर्वत्र द्रष्टव्या। एतत् सर्वं मनसि स्थापनीयम्। अग्रे अनेकत्र निर्णयाय उपयुज्यते। फलं श्रूयते चेत् तद् अङ्गं न, फलवत्वमेव तात्पर्यग्राहकं भवति। स्वतन्त्रम् उपासनं प्रसङ्गाद्विहितमिति मन्तव्यं। यथा तैत्तिरीये पञ्चकोशप्रक्रिया मध्ये कानिचित् उपासनानि प्रसङ्गाद्विहितानि, फलं श्रूयते तर्हि अस्तु तावदेव, प्रसङ्गाद्विहितानि भवन्ति पञ्चकोशनिरूपणावसरे। पञ्चकोशप्रकरणं तु निर्गुणब्रह्मणः अवबोधनार्थम् आनीतं, मध्ये प्रसङ्गात् कानिचित् उपासनानि विधीयन्ते, तद्भवति। तथा योजयितुं शक्यमासीत्। परन्तु किं भवति अन्ततो गत्वा अत्र एतत् सर्वं नास्ति। यतः यानि लिङ्गानि भवता प्राणलिङ्गानि, मुख्यप्राणलिङ्गानि इति जीवलिङ्गानि इति च उपन्यस्तानि, तानि ब्रह्मण्यपि योजयितुं शक्यानि। अतः अनन्यथा सिद्धानि न भवन्ति, किन्तु अन्यथा सिद्धान्येव इति इदानीं योज्यते भाष्यकारैः। तस्मात् किं भवति, अनन्यथा सिद्धं लिङ्गम् अत्र नास्ति जीवस्य मुख्यप्राणस्य वा। तस्मात् किं कर्तव्यम्, उपक्रमोपसंहाराभ्यां श्रुता या वाक्यैकवाक्यता, ब्रह्मपरत्वस्य उपपादिका या वाक्यैकवाक्यता सा परिपालनीया, रक्षणीया। तत्र मध्ये भङ्गो न कर्तव्यः, अगतिकागतिः नाश्रयणीया इति भविष्यति। तस्मात् ब्रह्मैव एकम् अत्र उपास्यं प्रतिपाद्यते। मध्ये उपासनविधिः कल्पनीया इति नास्ति, इदमेव उपासनाविधायकं वाक्यं, तत्र एकमेव उपासनं विधीयते, ब्रह्मैव उपास्यम् इति निर्णयो भवति इत्याशयः। इदं पठामः इदानीं। कथं योजनीयम् इत्येव पठनीयं, विषयाः समाप्ताः। तदपि नास्ति इदानीम्। अस्तु अस्तु, तदपि स्वीकर्तुं शक्यते। उपासनं कल्पनीयं खलु लिङ्गबलात्, नो चेत् एकमेव वाक्यं, तेन उक्तं सम्यगेव, एकमेव वाक्यम् उपासनात्रयं विधत्ते इत्युक्ते वाक्यभेदः। भिन्नं भिन्नं वाक्यम् उपासनाविधायकम् इत्युक्ते तत्र उपासीता इति नास्ति, उपासनविधिः कल्पनीया। तदपि कल्पनागौरवम् इदानीं नावश्यकम् इति सम्यगेव। इदानीं तु अस्माकं कार्यं स्वल्पमेव, यतः यानि जीवलिङ्गानि मुख्यप्राणलिङ्गानि उक्तानि तानि परमात्मपरतया कथं घटनीयानि इति वक्तव्यम् उच्यते। पश्यन्तु। मामेव विजानीहि इत्युपक्रम्य प्राणोऽस्मि प्रज्ञात्मा तं माम् आयुरमृतमित्युपास्व उक्त्वा अन्ते स एष प्राणः एव प्रज्ञात्मा आनन्दः अजरः अमृतः इत्येकरूपौ उपक्रमोपसंहारौ दृश्येते। तत्र अर्थैकत्वं युक्तम् आश्रयितुं न च ब्रह्मलिङ्गम् अन्यपरत्वेन परिणेतुं शक्यं। ब्रह्मलिङ्गं खलु तत् अन्यपरत्वेन अनन्यथा सिद्धं ब्रह्मलिङ्गमस्ति तदुच्यते। यद् ब्रह्मलिङ्गमस्ति तदप्यन्यथा सिद्धं चेत् पुनः क्लेशः। एवं तदप्यन्यथा सिद्धं वा न, तत्तु ब्रह्मलिङ्गम् अनन्यथा सिद्धम् इति सूचनीयं खलु भाष्यकारैः, तदुच्यते। न च ब्रह्मलिङ्गम् अन्यपरत्वेन परिणेतुं शक्यम्। इदं ब्रह्मलिङ्गम् अन्यपरत्वेन परिणेतुं, मुख्यार्थमादाय परिणेतुं न शक्यते। आनन्दत्वम्, अमृतत्वम्, अजरत्वम्, अमरत्वं, हिततमत्वम्, एतानि लिङ्गानि न शक्यते, कथञ्चिदेव योजयितुं शक्यते, मुख्यं न योजयितुं शक्यते, मुख्यं न योजयितुं शक्यते। जीवस्य जैवेन रूपेण न शक्यते, संसारित्वविशिष्टरूपेण न शक्यते। तर्हि जीवस्य शुद्धं रूपमादाय एव योजनीयं। शुद्धरूपं ब्रह्मैव तत्र गतं। तर्हि जीवस्य ब्रह्माभिन्नत्वम् आलोच्य खलु अजरत्वम् अमरत्वम् अधिकं योजनीयं, नो चेत् शरीरादिविशिष्ट एव सः इति कृत्वा योजयितुं न शक्यते। ब्रह्मणि तु स्वारस्येन योजयितुं शक्यते। अतः इदं ब्रह्मलिङ्गम् इति यानि लिङ्गानि उपन्यस्तानि तानि अनन्यथा सिद्धानि इति प्रथमतः अवधारणीयम्। दशानां भूतमात्राणां प्रज्ञामात्राणां च ब्रह्मणः अन्यत्र अर्पणानुपपत्तेः तदपि
या भूतमात्राः प्रज्ञामात्राः स्वर्पिताः प्रज्ञामात्राः प्राणे अर्पिताः इत्यस्ति। तत्र किम् एतेषां सर्वेषाम् अन्ततो गत्वा अर्पणस्थानम् आश्रयस्थानं तत्र अर्पितं नाम तदेव आश्रयः इति खलु अभिप्रायः। परम् अन्ततो गत्वा आश्रयस्थानं ब्रह्मापि भवति। भूतमात्राणाम् इन्द्रियाणां किं प्रज्ञामात्राणां च अन्ततो गत्वा अर्पणस्थानं किं भवति ब्रह्मापि भवति। भूतमात्राणां प्रज्ञामात्राणां च ब्रह्मणः अन्यत्र मुख्यः आश्रयः ब्रह्मैव भवति न अन्यः इति। एवं तदिदानीं ब्रह्मलिङ्गं न भवति इति न। जीवः आश्रयो भवति भोः, परन्तु जीवोपि अवान्तरः आश्रयः, मुख्यः आश्रयस्तु परमात्मैव इति। दशानां भूतमात्राणां प्रज्ञामात्राणां दशानां भूतमात्राणां प्रज्ञामात्राणां च इति योजयित्वा पञ्च योजयित्वा दश। ब्रह्मणः अन्यत्र अर्पणानुपत्ते तथा वा अस्तु। तर्हि दशत्वं प्रत्येकं स्वीकृत्य व्याख्यानम् अस्तु तदेव सम्यक्। भूतमात्राणां दशत्वं प्रज्ञामात्राणां च दशत्वं कथञ्चित् योजितमस्ति। अस्तु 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 व्याख्याने तथा योजितं च तथैव स्वीकुर्मः। तैः टिप्पणी लिखिता इत्युक्ते रत्नप्रभां दृष्ट्वा एव रत्नप्रभायामस्ति न्याय इति वा न्यायनिर्णयः। तैः क्वचित् न्यायनिर्णयात् स्वीकृत्य लिखितं, क्वचित् रत्नप्रभातः स्वीकृत्य लिखितम्। अस्तु एतादृशविषये ईषद्व्याख्यानभेदादिकमपि भवति, तत्र आग्रहो नास्ति। आश्रितत्वाच्च इति सूत्रस्य व्याख्यानं भोः। जीवमुख्यप्राणलिङ्गान्नेति चेन्न उपासात् त्रैविध्यापत्तेः आश्रितत्वात् इत्यस्य व्याख्यानम् आश्रितत्वाच्च इति। अन्यत्रापि ब्रह्मलिङ्गवशात् प्राणशब्दस्य ब्रह्मणि प्रवृत्तेः आश्रितत्वाच्च इति योजनम्। आश्रितत्वाच्च इत्यस्य अर्थः ब्रह्मलिङ्गवशात् अन्यत्रापि प्राणशब्दस्य ब्रह्मपरत्वस्य आश्रितत्वात्। अन्यत्रापि प्राणाधिकरणे प्राणशब्दस्य ब्रह्मपरत्वम् आश्रितं कुतः ब्रह्मलिङ्गदर्शनात् इत्यर्थः आश्रितत्वाच्च इति इत्यस्य। अनन्तरम् इह तद्योग इहापि तस्य सम्भवः वर्तते, तस्य व्याख्यानम् इहापि च हिततमत्वोपन्यासादि ब्रह्मलिङ्गयोगात् ब्रह्मोपदेशे वायम् इति गम्यते सूत्रार्थव्याख्यानं जातम्। यत्तु मुख्यप्राणलिङ्गं दर्शितम् इदं शरीरं परिगृह्य उत्थापयति इति। इदं शरीरं परिगृह्य उत्थापयति इति मुख्यप्राणस्य लिङ्गं। मुख्यप्राणे अयं धर्मः वर्तते, तावता ब्रह्मणः लिङ्गं न इति वक्तुं शक्यते वा? न शक्यते इति वदति। तदसत् प्राणव्यापारस्यापि परमात्मायत्तत्वात् परमात्मन्युपचरितुं शक्यत्वात्। परमात्मन्यपि इदं लिङ्गम् उपचरितुं शक्यते। उपचरितुं शक्यते इति कुतः इत्युक्ते शुद्धे ब्रह्मणि धर्म एव नास्ति इति मत्वा उपचारः इति तावदेव, न भवति इति अर्थो न। नाम व्यावहारिकं ब्रह्मणि भवत्येव। न प्राणेन नापानेन मर्त्यो जीवति कश्चन इतरेण तु जीवन्ति यस्मिन्नेतौ उपाश्रितौ इति श्रुतेः। प्राणेन वा अपानेन वा मर्त्यो न जीवति, इतरेण तु जीवन्ति। केन? प्राणापानौ अपि यत्र आश्रितौ परमात्मन्याश्रितौ तद्बलादेव तदनुग्रहादेव सर्वे जीवन्ति इति श्रुतिः अस्ति। तस्मात् इदं शरीरं परिगृह्य उत्थापयति इति तु प्राणे एव योजयितुं शक्यते इति नास्ति, ब्रह्मण्यपि योजयितुं शक्यते। तस्मात् मुख्यप्राणस्य इदम् असाधारणं लिङ्गं न भवति। यदपि न वाचं विजिज्ञासीत वक्तारं विद्यात् इत्यादि जीवलिङ्गं दर्शितं। जीवलिङ्गं ब्रह्म न वक्ति, जीवः खलु वक्ति इत्यभिप्रायेण इदं जीवलिङ्गम् इति दर्शितं। तदपि न ब्रह्मपक्षे ब्रह्मपक्षं न निवारयति। ब्रह्मपक्षस्य व्यावर्तकं न भवति।
न हि जीवः कुतः तत् कथं योजनीयम् इत्युक्ते न हि जीवः नाम अत्यन्तभिन्नो ब्रह्मणः अत्यन्तभिन्नः इति पदार्थो नास्ति एवं योजयितुं शक्यते इति तत् कथञ्चित् योजनमेव इदं तु अत्यन्तं सम्यक् योजनमिति न जीवब्रह्मणः ब्रह्मणोः शास्त्रीयम् अभेदम् आदाय जीवोऽपि ब्रह्मापि जैवेन रूपेण वक्ति इति वक्तुं शक्यते इति इदानीं तथा वक्तव्यं ब्रह्मैव अत्र उच्यते इति प्रथमतः निर्णयः तर्हि कथं ब्रह्मणो वक्तृत्वं कथम् इति जैवेन रूपेण इति एवं बहुत्र योजनं क्रियते जीव एव इति निर्णयो जातश्चेत् जीवस्य ब्राह्मणेन रूपेण केचन धर्माः उपदिश्यन्ते जीवब्रह्मणोः ऐक्यम् अभिप्रेत्य जीवस्य पारमेश्वरेण रूपेण केचन धर्माः जीवस्य उच्यन्ते कदाचित् अत्रापि ब्रह्मैव अत्र उच्यते इति निश्चित्यापि कानिचित् जीवलिङ्गानि श्रूयन्ते वा तर्हि किं कर्तव्यं ब्रह्मण एव जीवभावेन एते धर्माः भवन्ति शरीरम् अनुप्राविशत् इति श्रुते इदं सृष्ट्वा अनुप्राविशत् इति वर्तते खलु तस्मात् परमात्मैव अत्र उच्यते इति निर्णयं कृत्वापि जीवधर्मः योजयितुं न शक्यते इति न कथं योजनीयं परमात्मना एव जैवेन रूपेण वक्तृत्वं सम्भवति न शक्यते कथं योजनीयं शक्यते वा न शक्यते मुख्यार्थत्यागः कर्तव्यः भवति मुख्यार्थत्यागम् अकृत्वा वा अजरः इत्यस्य मुख्यार्थः न त्यक्तव्यः अमरः इत्यस्य मुख्यार्थो न त्यक्तव्यः भवताम् आशयः एवं वर्तते मुख्यार्थत्यागं न कुर्मः ब्रह्मण एव ते धर्माः ब्रह्मण एव ते धर्माः परन्तु अत्र जीवः उपास्यः इदानीं जीवस्यैव अत्र उपासनं वर्तते ब्रह्मधर्मः कथं श्रूयते तर्हि इत्युक्ते जीवस्य वस्तुतः शास्त्रीयरीत्या ब्रह्म ऐक्यमस्ति तर्हि ब्रह्मधर्मादाय ब्रह्मधर्मं पुरस्कृत्य जीवस्यैव अत्र उपासनम् इति एतावता इदं जीवलिङ्गम् इति भवति वा जीवलिङ्गम् इति तु न भवति एतावतापि तथा न जीवलिङ्गं ब्रह्मलिङ्गम् इत्यादि शब्दानां कश्चित् अर्थनिष्कर्षः क्रियते इदानीं जीवलिङ्गम् इति कदा उच्यते जीवेतरम् अद्वारीकृत्य जीवोपस्थापकं चेत् जीवलिङ्गं ब्रह्मलिङ्गम् इत्युक्ते ब्रह्मेतर अद्वारक ब्रह्मोपस्थापकं ब्रह्मेतर अद्वारकं यद् ब्रह्मोपस्थापकं ब्रह्मेतरत् किञ्चित् अनुपस्थाप्य ब्रह्मोपस्थापकं यदि भवति तर्हि ब्रह्मलिङ्गम् इति व्यवहारः जीवेतरद् अद्वारीकृत्य जीवोपस्थापकं यदि भवति तर्हि जीवलिङ्गम् इति व्यवहारः इति जीवलिङ्गं ब्रह्मलिङ्गं लिङ्गम् इति व्यवहारः तदैव तदितरद् अद्वारीकृत्य तत्प्रतिपादकं तल्लिङ्गम् इति उच्यते एवं परिष्कारो वर्तते इदानीम् उपक्रमे उपसंहारे च यत् श्रुतं तद् ब्रह्मलिङ्गम् इति अस्माभिः उक्तम् इदं ब्रह्मलिङ्गं न जीवे योजनीयं जीवलिङ्गम् इति भवता वक्तव्यं जीवे योजनीयं चेत् जीवे योजनीयं चेत् एवं योजयितुं शक्यते भवदुक्तरीत्या सम्यक् अवगन्तव्यं जीवे योजनमन्यत् जीवलिङ्गत्वमन्यत् सम्यक् अवगन्तव्यम् इदानीं पश्यतु न समापितवान् इदं समापयामि उपक्रमे उपसंहारे च यत् श्रुतं तत् ब्रह्मलिङ्गमेव जीवे योजनीयं चेत् कथं योजनीयं जीव एव अत्र उच्यते परन्तु ब्राह्मेण रूपेण उच्यते
तर्हि ब्रह्मोपस्थितिम् अद्वारीकृत्य इदं जीवे योजयितुं शक्यते वा? ब्रह्मणः उपस्थितौ ब्रह्म तु अजरम् अमृतं हिततमं भवति, जीवश्च ब्रह्मैव नापरः। तस्मात् ब्रह्मोपस्थितिद्वारा इदं जीवे योजनीयं चेत् इदं ब्रह्मोपस्थितिद्वारा जीवे योजनीयं चेत् इदं जीवलिङ्गं न भवति। जातम् उपक्रमे श्रुतम् अजरत्वम् अमरत्वम् इत्यादिकं ब्रह्मणि योजयितुं जीवोपस्थितिरपेक्षते वा? नापेक्षते। किमपि अनालोच्य ब्रह्मणि योजयितुं शक्यते किल? तस्मात् तद् ब्रह्मलिङ्गम् इति भवता अङ्गीकृतं, ब्रह्मलिङ्गमेव। तर्हि भवता प्रष्टव्यम् इदं तर्हि जीवलिङ्गम् इति अहमेव वदामि, भवताम् आशयः समीचीनः, अहं वदामि। इदं तर्हि जीवलिङ्गं न इति कथं वक्तुं शक्यते? वक्तृत्वं ब्रह्मणो धर्मो नास्ति। यदि ब्रह्मणो किल जीवं वक्तुं ब्रह्मणः अपेक्षा नास्ति। अत्र अनेन वाक्येन जीवस्य उपस्थितिं सम्पादयितुं ब्रह्मणः अपेक्षा नास्ति। तस्मात् इदं जीवलिङ्गं न तु ब्रह्मलिङ्गम् इति खलु वक्तव्यम्। अङ्गीक्रियते, अवश्यम् अङ्गीक्रियते। इदं जीवलिङ्गमेव ब्रह्मलिङ्गं न इति सम्यक् अङ्गीकरोमि, कोऽपि क्लेशो नास्ति। तर्हि जीवस्य निर्णयः कर्तव्यः इति चेत् न। कुतः इत्युक्ते यद्यपि इदं जीवलिङ्गमेव जीवलिङ्गमेव, यतः ब्रह्मोपस्थितिं विना जीवे योजयितुं शक्यते, ब्रह्मलिङ्गं न। कुतः ब्रह्मणि योजनीयं चेत् जीवोपस्थितिं द्वारीकृत्यैव ब्रह्मणि योजयितुं शक्यते, तस्मात् ब्रह्मलिङ्गं न। तथापि ब्रह्मणि योज्यते इत्येव उक्तं। जीवलिङ्गमपि सत् इदं ब्रह्मणि बलात् विपरिणम्य योज्यते इत्येव उक्तम्। इदं वस्तुगत्या योज्यते, तर्हि तद् जीवपरतया योज्यताम् इति पुनः प्रश्नः। उपक्रमे उपसंहारे च श्रुतं इदं मध्ये पतितं जीवलिङ्गं जीवलिङ्गमेव न परिवर्तनीयं, ब्रह्मणि बलात् योज्यते, ब्रह्मपरत्वे निर्णीते। कथम्? उपक्रमोपसंहाराभ्यां। तर्हि पृच्छति उपक्रमोपसंहारयोः विद्यमानं यत् ब्रह्मलिङ्गं तद् जीवपरतया योज्यतां, ब्रह्मलिङ्गमेव भवतु जीवपरतया योज्यताम् इत्युक्ते उपक्रमे उपसंहारे श्रुतत्वमेव बलम्। तस्य बलाधायकं तदेव। उपक्रमे उपसंहारे श्रुतं किल, तेन बलं लभ्यते, तस्य समबलत्वं नास्ति। सम्यक् आगतं, समबलत्वं नास्ति। कुत्र श्रुतिः अस्ति? किं भवतः किमपि उच्यते? उपक्रमे उपसंहारे च श्रुतत्वादेव तत् न तस्य चलनं न कर्तव्यं। तस्मात् उपक्रमोपसंहारयोः प्रकरणस्य एकवाक्यता लब्धा। अत एव एकम् अन्योन्याश्रयं पृच्छन्ति, प्रसङ्गात् वदामि, इदम् उक्त्वा अद्य समापयामि। अधिकरणं समापनीयमिति चिन्तितं न, परन्तु एतत् सर्वं वक्तव्यं खलु, अन्यथा किं स्वारस्यं भवति? एवम् उक्त्वा गम्यते चेत् उपयोगो न स्यात्। केचन एवं पृच्छन्ति, उपक्रमोपसंहारयोः श्रुतम् इति कृत्वा तत् तात्पर्यग्राहकं कथं भवति इति। कुतः? उपक्रमे उपसंहारे च श्रुतं वाक्यम् इदानीं ब्रह्मलिङ्गं तत्र वर्तते इति कृत्वा ब्रह्मपरम् इति निर्णीयते। तर्हि उपक्रमे उपसंहारे च ब्रह्मपरत्वे वाक्ययोः ब्रह्मपरत्वं निश्चीयते। तदनुसारेण मध्ये विद्यमानानि वाक्यानि नेयानि इति किल व्यवहारः। अयं व्यवहारः असङ्गतः अन्योन्याश्रयग्रस्तत्वात् इति केचन पृच्छन्ति। कुतः इत्युक्ते उपक्रमे उपसंहारे च श्रुतयोर्वाक्ययोः तात्पर्यार्थनिर्णयः मध्ये विद्यमानानि वाक्यानि अपरीक्ष्य केनचित् कर्तुं शक्यते वा? न शक्यते। मध्ये विद्यमानानि वाक्यानि अपरीक्ष्य तस्य यः कोऽपि अर्थो भवतु इत्युक्त्वा उपक्रमे उपसंहारे च विद्यमानयोः वाक्ययोः तात्पर्यनिर्णयः कर्तुं शक्यते वा? न शक्यते। तर्हि मध्ये विद्यमानानि वाक्यानि परीक्षणीयानि।
अस्तु मध्ये विद्यमानानां वाक्यानां तात्पर्यनिर्णयः उपक्रमोपसंहारयोर्विद्यमानं वाक्यस्य तात्पर्यनिर्णयं विना शक्यते वा? तदपि न शक्यते। तर्हि उपक्रमोपसंहारयोः उपक्रमोपसंहारौ तात्पर्यलिङ्गम् इत्यस्य अर्थः कः इति पृच्छति। तद् वक्तव्यं खलु। यदा तत् लिङ्गम् अत्र सूत्रकारेण उपन्यस्यते तदानीं तस्य अभिप्रायो वक्तव्यः इति कृत्वा मया उच्यते। उपसंहारयोः यः अर्थः सः यदि सन्दिग्धः स्यात् तर्हि मध्यस्थानां वाक्यानां तात्पर्यं निर्णयैव तयोः तात्पर्यं निर्णयकरणीयमस्ति। एवं करोति। असन्दिग्धश्चेत् तथा आवश्यकता नास्ति। कथम् असन्दिग्धः? इदानीम् अनन्यथा सिद्धं लिङ्गम् उपक्रमे विद्यमानं लिङ्गं ब्रह्मणि सम्यगेव एवं भवता मार्गे एव आगतम् अहमेव वदामि। सम्यगेव सम्यगेव। असन्दिग्धः इत्युक्ते निश्चयः खलु। कथं निश्चितं तदेव उच्यते। न निश्चेतुं शक्यते। अन्येषां व्यावृत्तिकं खलु निश्चयः जायते। न एवम् अस्माकम् एवम् अभिप्रायः अस्ति। प्रश्नः एवं कृतः उपक्रमोपसंहारयोरेकरूप्यम् इत्यस्य अर्थः कः? एकविषयकत्वेन निर्णीत उपक्रमोपसंहारवत्वम् इत्यर्थः। एकपरत्वेन निर्णीत उपक्रमोपसंहारवत्वम् एकविषयतात्पर्यक उपक्रमोपसंहारवत्वम् इदमेव एकं तात्पर्यलिङ्गमिति वक्तव्यम्। उपक्रमोपसंहारौ इत्यनेन किमुच्यते? एकपरत्वेन निर्णीततात्पर्यक उपक्रमोपसंहारवत्वम् इति उच्यते चेत् एकपरत्वेन निर्णीततात्पर्यकं त्वं कथं तात्पर्यनिर्णये कथं मध्यस्थानि वाक्यानि अपरीक्ष्य इति प्रश्नः कृतः। तर्हि एतन्निर्णयाय तदपेक्षा तन्निर्णयाय एतदपेक्षा इत्यन्योन्याश्रये पृष्टः। अतः किं कर्तव्यम्? उपक्रमोपसंहारौ इत्यस्य एकपरत्वेन निर्णीततात्पर्यक उपक्रमोपसंहारवत्वम् इति परिष्कारो न कर्तव्यः। किन्तु मध्यस्थवाक्य अपर्यालोचनदशायामपि मध्यस्थवाक्य अपर्यालोचनदशायां सन्देह अयोग्य एकपर उपक्रमोपसंहारवत्वं तावदेव। अस्य अर्थः कः? भवान् उपक्रमवाक्यमात्रं पश्यति, उपसंहारवाक्यं मात्रं पश्यति। तस्यां दशायाम् उपक्रमस्थवाक्यस्य ब्रह्मपरत्वे ते सन्देहो न भवेत्। तदपि सन्दिग्धं चेत् तेन उपयोगो नास्ति। अवगतं वा? तद्वाक्यमात्रदर्शनकाले तावदेव अस्माकम् अपेक्षते। उपक्रमस्थवाक्यदर्शनं भवान् करोति, उपसंहारस्थवाक्यदर्शनं करोति। तावन्मात्रदर्शनकाले इदं ब्रह्मपरम् इति प्रतीतिर्जायते वा? पर्याप्तम्। अन्य अद्वारकब्रह्मप्रतीतिर्जायते वा? हितपदमं पृच्छति तर्हि ब्रह्मैव पृष्टं स्यात्। संभावनापि पर्याप्ता इति। स्वल्पसन्देहः अस्ति चेदपि संभावनापि पर्याप्ता। संभाव्यमान ब्रह्मपरत्वमपि पर्याप्तं नापेक्षते। निर्णीततात्पर्यकत्वं घटितं चेत् अन्योन्याश्रयः। तावदेव। सन्दिग्धतात्पर्यकं न भवेत्। तावन्मात्रदर्शनेनापि सन्दिग्धतात्पर्यकं न भवेत्। मध्यस्थानि वाक्यानि भवान् न गणयतु। उपक्रमे उपसंहारे च विद्यमानं वाक्यं पश्यतु। तद्वाक्यं किं परमिति प्रतीयते? ब्रह्मपरमिति प्रतीयते वा? पर्याप्तं। ब्रह्मपर उपक्रमोपसंहारवत्वरूपं तात्पर्यलिङ्गं जातं, परिनिष्पन्नं। तावता तस्य तात्पर्यनिर्णयो जातः इति न, परन्तु तावन्मात्रेण इदं तात्पर्यनिर्णायकत्वेन व्यवह्रियते, अन्यथा अन्योन्याश्रये एव। प्रतीतिः का जायते द्रष्टव्यम्। उपक्रमस्थवाक्यं पठतः इदं ब्रह्मपरमेव इति असन्दिग्धा काचन प्रतीतिः आपातप्रतीतिरेव भवतु, सन्देह अविशिष्टा प्रतीतिर्भवेत्। कदाचित् सन्देहः पश्चात् भविष्यति। मध्यस्थानि इदानीं सन्देहो जातः खलु। अत्र उपक्रममात्रं श्रुत्वा ब्रह्म इति प्रतीयते, मध्ये पठ्यते तर्हि सन्देहो जातः। तर्हि मध्ये अपठनदशायाम् अनुत्पन्नसन्देहवत्वम् अपेक्षते। मध्ये अपठनदशायां मध्यस्थवाक्यानाम् अपरीक्षादशायां सन्देहो न जायते, ब्रह्मपरत्वं प्रतीयते। तादृश उपक्रमोपसंहारो वर्तते चेत् तात्पर्यलिङ्गमिति अस्माभिः व्यवहर्तुं शक्यते। तदत्र अस्ति वा? अस्ति। तर्हि उत्सर्गतः किं भवति? अस्य प्रकरणस्य वाक्यैकवाक्यता प्रतीयते। सापि उत्सर्गतः एव बलवद्बाधके सति उपेक्ष्यते। अत्र बलवद्बाधकमस्ति वा? बलवद्बाधकं नास्ति। बलवद्बाधकं नास्ति।
इन्द्रस्तु दूरनिरस्तः मुख्यप्राणस्यापि लिङ्गानि यानि तानि मुख्यप्राणलिङ्गानि न सन्ति ब्रह्मण्यपि योजयितुं शक्यन्ते इति स्थितं मुख्यप्राणलिङ्गान्येव न ब्रह्मण्यपि योजयितुं शक्यन्ते जीवलिङ्गं जीवलिङ्गं भवति परन्तु ब्रह्मपरतया कथञ्चित् योजयितुं शक्यते तर्हि लिङ्गानि सन्ति सर्वेषां लिङ्गानि सन्ति इति स्वीकुर्मश्चेदपि कश्चित् वदेत् मुख्यप्राणस्यापि लिङ्गमेव इदम् अत्र यद् लिङ्गं मुख्यप्राणस्य लिङ्गम् इत्युक्तम् इदं शरीरं परिगृह्य उत्थापयति इति तत् मुख्यप्राणे योजयितुं ब्रह्मणः उपस्थितिरपेक्षते वा ब्रह्म अद्वारीकृत्यापि मुख्यप्राणे योजयितुं शक्यते इदं शरीरं परिगृह्य उत्थापयति इति इदं शरीरं परिगृह्य उत्थापयति प्राणः न ब्रह्मस्वरूपम् अनालोच्यापि तावदेव ब्रह्मणः अनुग्रहं विना शक्यते इति मया नोच्यते परन्तु ब्रह्मविचारम् अकृत्वापि प्राणः बुद्धौ ग्रहीतुं शक्यते किल अस्ति तावदेव पर्याप्तं तर्हि प्राणलिङ्गमिति वक्तुं शक्यते तस्मात् अत्र प्राणलिङ्गमस्ति इति स्वीकर्तव्यं देवतात्मलिङ्गं तु नास्ति तत् अनन्यथा सिद्धम् इति वक्तुं न शक्यते अन्यथा सिद्धमेव तत् इन्द्रः वदति इत्येतावन्मात्रेण तद् इन्द्रलिङ्गम् इति नास्ति तत् त्यक्तुं शक्यते परन्तु प्राणलिङ्गमस्ति भोः जीवलिङ्गमपि अस्ति अत एव जीवमुख्यप्राणलिङ्गादित्येव सूत्रकारेण लिङ्गपदं प्रयुक्तं जीवलिङ्गमपि अस्ति प्राणलिङ्गमपि अस्ति तद् जीवलिङ्गमेव प्राणलिङ्गमेव परन्तु ब्रह्मणि कथञ्चित् योजनं सम्भवति तर्हि लिङ्गमस्ति नास्ति इति न लिङ्गानां बहूनां सत्त्वे किं लिङ्गं प्रबलं कर्तव्यम् इत्युक्ते इदानीम् उपक्रमे उपसंहारे श्रुतं लिङ्गं कस्य लिङ्गम् इति परीक्षणीयं विनिगमनाविरहे किं कर्तव्यम् उपक्रमोपसंहार्योर्विद्यमानं लिङ्गं कस्य ब्रह्मणः तर्हि ब्रह्मैव अन्या गतिर्नास्ति इति तदपि उपक्रमे उपसंहारे च श्रुतम् इति कृत्वा वाक्यैकवाक्यता प्रतीयते तस्मात् एकस्य कस्यचित् इदं प्रकरणं तस्मात् मध्ये श्रुतानि लिङ्गानि अन्यथा बलात् नेयान्येव बलादेव नीतानि इदानीं प्राणलिङ्गं जीवलिङ्गञ्च बलादेव ब्रह्मपरतया नीतं योजितं अस्ति प्रतीतिमात्रेण तात्पर्यग्राहकत्वम् उच्यते असन्दिग्धा प्रतीतिः अपेक्षते मध्ये विद्यमानानां वाक्यानाम् अपरीक्षादशायाम् असन्दिग्धा ब्रह्मपरत्वप्रतीतिः अन्य अद्वारक ब्रह्मप्रतीतिरपेक्षते उपक्रमेपि अपेक्षते उपसंहारेपि अपेक्षते तर्हि उपक्रमोपसंहारयोर्विद्यमानं ब्रह्मलिङ्गम् इति वक्तुं शक्यते एवमेव तात्पर्यनिर्णयस्तु पश्चात् कार्यः इदानीं तात्पर्यनिर्णयो जातः इदानीं तत् असन्दिग्धं ब्रह्मपरमेव इति निर्णीततात्पर्यकं जातं कदा अन्येषां लिङ्गानां तत्परतया योजयितुं शक्यत्वे कथञ्चिदपि न शक्यते चेत् त्यक्तव्यमेव इदानीं कथञ्चित् शक्यते खलु अतः क्लेशो नास्ति इति अभिप्रायः बहुकालः गतः अस्तु